यस्य नः कुलपतेन्वत्कुलाभिरामं श्रीमहत्तदङ्ग्रियुगलं प्रणमामि मूर्ध्नाः भूतं सरश्च महदाह्वय पट्टनाथ श्रीभक्तिसारकुलशेखर योगी मोहन भक्तान् विरेणुपरकाल यतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं गुरुमुखमनधीत्य प्राहवेदानशेषान् गणपतिपरिक्लुप्तं शुल्कमातादुकामः सुशिरममरवन्द्यं रङ्गनाथस्य साक्षात् द्विजपुरतिलकं तं विष्णुचित्तं नमामि इन्नार्कडमदिल शूर्विल्लिपुत्तोरट् मन्नार्कடல் கமலம் சூடினோம் முன்னாள் கிளியறுத்தோம் என்று ரைத்தோம் கீழ்மையில் சேரும் வழியறுத்தோம் பாண்டியன் கொண்டாடப்பட்டர் பிரான் வந்தான் என்று ஈண்டிய செங்கம் எழுத்தோத வேண்டிய வேதங்களோது விரைந்து கிளியறுத்தான் பாதங்கள் பத்தோ ஸ்ரீ பெரியாழ்வார் திருவடிகளே சரணம். श्रीमन्लक्ष्मणयोगिपुङ्गवमहापूर्णो मुनिं यामुनं रामं पद्मविलोचनं मुनिवरं नाथहं षटद्वेषणं सेनेशं श्रियमिन्दिरा सहचरं नारायणं संश्रये. अस्मद्गुरुभ्यो नमः. अस्मदं परमगुरुभ्यो नमः. अस्मदस्सर्वगुरुभ्यो नमः. श्रीमते रामानुजाय नमः. श्री आराङ्कुशदासाय नमः. श्रीमतं यामुनाहमुनये नमः. श्रीराममिष्टाय नमः. श्री पुण्डरीकाक्षाय नमः. श्रियै नमः. श्रीधराय नमः. श्रीं परमहंस परिव्राजकाचार्यः मधुरकविः श्री रामानुजय स्वामी तिरुवडुगुळे शरणं. परमहंस परिव्राजकाचार्य श्री श्री सव्यसाची स्वामी तिरुवडुगुळे शरणम् इति. देवीं वाचमजनयं तदेवाहां तां विश्वरूपाः पशवो वदन्ति सानो मन्त्रेशो मूर्जन्दुहानाय धेनोर्वागुस्मानवसुस्पदयितुं ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं चामिन्द्रश्चाग्निश्च रास्तन्दारयतां ध्रुवम् अयं मुहूर्तो सुमुहूर्तो स्वस्तिर्भवन्तो महान्तो अनुहं गृह्णन्तु इति भगवन्तं विज्ञाप्य देवतवेసి నమస్కారం చేసుకోండి. इति भगवन्तं विज्ञाप्य अमिष्मिञ्चे नमः सदसे नमः सदसस्पतये नमः सकीनां पुरोधानां चक्षुषे नमो दिवे नमः पृथिव्ये सम्प्रदस्तभावे गोपाय एतां सभ्यां सभासदः स्वानिन्द्रियावतन्तु सर्वमायारुपासतं सर्वेभ्यः श्री वैष्णवेभ्यो भागवतोत्तमेभ्यो नमः इति సభాం ప్రాప్య అక్షంతరం పైన వేసేసి జ్ఞానమూర్తి నమస్కారం చేసుకొని కూర్చోండి. ఇతి మాసనేముపవిశ్యాగ యోనా పృథివీ భవానుచ్చరాని భీషణీయశ్చన్న ధర్మసప్రతాగ ఇతి భూమిహిం సంప్రాప్య అస్తహం ప్రాచాల్య చేపన్నీలేసి చేకట్టు అపవిత్రః పవిత్రో వా సర్వ అస్తాంగతో వివాహాయ స్మరేతు పుండరీకాక్షం సభాభ్యాంతరం శుచిః ఆచమ్యాగ అచ్యుతాయ నమః. తీర్థం నోటి తీసుకోండి 3 సార్లు. అచ్యుతాయ నమః, అనంతాయ నమః, శ్రీం గోవిందాయ నమః. పునః తుమ్యాగ ఇంకోసారి ఓం అచ్యుతాయ నమః, అనంతాయ నమః, శ్రీం గోవిందాయ నమః. విష్ణవే నమః. మళ్ళీ చేకట్టుకుని శ్రీ విష్ణవే నమః. పవిత్రంగం కృత్వా అక్షంతం కొంచెం తలపైన వేసుకొని అమ్మాయి కొంచెం వేసేసి పవిత్రంగం కృత్వా ప్రాణానాయిభ్యః ఓం అంగన్యాసాధిం కృత్వా ఓం కేశవాయ నమః, నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః. ప్రాణానాయిభ్యః ఓం భూః ఓం భువః ఓం సువః ఓం మహః ఓం జనః ఓం తపః ఓం సత్యం దత్తః పితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. అపో జ్యోతిరసోమృతం బ్రహ్మాపో భవస్వరోః.
ओम तंपरा सागरोत्पन्ना विष्णुनाः विद्रुतकरें पूजिताहं सर्वदेवेश्च पाञ्चजन्या नमोस्तुते दर्शनाः देव शङ्कस्याः स्पर्शनेन तु किं पुनः विलयं यान्ति पापानीमवद्भास्करोधयात् नत्वा शङ्कं करे स्पृष्ट्वा मन्त्रे ये विश्च वैष्णवैः यन्नापैतदेवेशं तस्याः पुण्यमनन्तकम् चैतन्यं पिट्को कलशस्य मुखे विष्णुः कण्ठे लक्ष्मीः समाशिताः मूले तत्रः स्थितः ब्रह्म मध्ये मातृगणास्पदाः कुक्षतो सागरः सर्वे सप्तद्वीपा वसुन्धर ऋग्वेदो यजुर्वेदः सामवेदो अथर्वणः अंगैश्च सहिता गणशाम्बुः समाशिताः मायां तदेव पूजार्थं दुरितक्षयकारक गङ्गे च यमुनीं चैव गोदावरी सरस्वती नर्मदा सिन्धु कावेरीं जलेऽस्मिन् सन्निधं गृहो वो विराजायै नमः विराजानदिमावाहयामि तीर्थराज परब्रह्मणे नमः ओम नमो नारायणाय अर्घ्यं परिकल्पयामि नमो नारायणाय आद्यं परिकल्पयामि नमो नारायणाय आचमनीयं परिकल्पयामि नमो नारायणाय स्नानीयं परिकल्पयामि नमो नारायणाय शुद्धोदकं परिकल्पयामि अर्घ्यपात्रे ओम लक्ष्मी नमः पाद्यपात्रे ओम पितृभ्यो नमः आचमनीयपात्रे सरस्वती नमः स्थानीयपात्रे वरुणाय नमः शुद्धोदकपात्रे ओम शान्ते नमः नीलालवङ्गपच्चकर्पूरादिः दिव्यः परिमलः गन्धादिः निक्षिप्यां श्रीः तुलसीः दळानि च పూలాక్షంతుల చేత పట్టుకొని విశ్వసేనను ప్రార్థన చేసుకోండి దశానాం దివ్య సూరీనాం షటకోపాదియోగినాం దేశికేంద్రం దయా సింధుం వందేహం సైన్యనాయకం గురుభ్యశ్చ नमो वाग्मदेमहि प्रणीमहि तदन्त्राध्योजं पदे जगतां पतिः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनमध्यायेतु सर्वविघ्नोपशान्तये यस्याः विरतवक्त्राभ्याः पारुषद्यापरशं विघ्नं सततं विश्वक्सेनं तमहाश्रये ॐ भोः विश्वक्सेनमावाहयामि अदर्पल्पैर्मेण्डि ओम भोः विश्वक्सेनमावाहयामि विश्वक्सेनमावाहयामि भवस्वः विश्वक्सेनाय नमः ध्यायामि ज्ञानं समर्पयामि आवाहयामि आसनं समर्पयामि श्री विश्वक्सेन देवताभ्यो नमः हस्तयोः अर्घ्यं समर्पयामि पादारविन्दयोः पादयोः पाद्यं समर्पयामि मुखे आचमनमाचमनीयं समर्पयामि श्री विश्वक्सेनाय नमः आचमनान्तरमध्यतः शुद्धोदकः स्नानहम् आपो इष्टामयो भवः स्नानभूति ददातन महेरणाय दक्षसेयोवश्वदमोदः तस्य हाताय नमः उषतीर्वमाद्रघातस्मारङ्गमामोमिस्य क्षयाजिर्नसामापो जनयतां जनः इति हिं शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्तरमध्ये वस्त्रार्थ नक्षदानं समर्पयामि अक्षन्तपञ्चमे अक्षदानं समर्पयामि ऊर्ध्वः पुण्ड्रार्थे मरिद्राः कुङ्कुमः सिन्दूराणि समर्पयामि कुङ्कुमसिन्दूराणि समर्पयामि अतः परिमलः गन्धानि हिन्दारयामि परिमलगन्धानि पुष्पैः पूजयामि योपाहं पुष्पं वेदाः पुष्पवान् प्रजावान् पशुमान् भवतीति पुष्पमालिकां धारयामि अतः नाम पूजां च करिष्ये ओम श्रीं श्रियै नमः ओम श्रीं श्रियै नमः ओ अक्षंतलक्रे दर्पलपैन ओम श्रीं श्रियै नमः विश्वक्सेनाय नमः चतुर्बाहुवे नमः शंकुचक्रगदाधराय नमः मुकुन्दहत्वालनिलयाय नमः सूत्रवतेनाथाय नमः विश्वाहारक्षा परायणाय नमः विश्वक्सेन देवताभ्यो नमः इति हिं नानाविधाः परिमलः पत्रः पुष्पाणि समर्पयामि अतमानन्दः धूपहं दूरसेन दूर्वा दूर्वतं यो स्माहां दूर्वतेः तं दूर्वयं वयं दूर्वाहमस्तुं देवाः नामसे इति मानन्दः
धूपमार्घ्रापयामि दशाङ्गुलं शुक्लं धूपं सुगन्धं च सुमनोहरं कपिलाकृतसंयुक्तं धूपोऽयं प्रतिगुह्यतामानन्दः धूपमार्घ्रापयामि अतः प्रत्यक्षदीपं दर्शयामि सुदेवस्याः जातवेदो पद्मं निररतिं ममाः पशोगश्च मह्यमावघर्जीवनं च दिशोऽहं दशकान् इति दिव्यः दीपं दर्शयामि कुदेवस्याः जातवेदो पद्मं निररतिं ममाः पशोगश्च मह्यमावघर्जीवनं च दिशोऽहं दशकान् धूपादीपान्तरमध्ये अर्घ्यं समर्पयामि आदयोः पाद्यं समर्पयामि मुखे माचमनम् आचमनीयं समर्पयामि विश्वक्सेनाय नमः कदलीफलकं नैवेद्यं निवेदयामि सत्यहं दत्तेनः परसिञ्चयामि ताम्बूलं पैन पेट्ट सत्यहं दत्तेनः परसिञ्चयामि कामधेनुः स्मरामि अमृतमस्तोः अमृतो विदानमसिः प्राणाय स्वाहा व्यानाय स्वाहा अपानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे परमात्मने नमः इति निवेदनं समर्पयामि मङ्गलघनीराजनं दर्शयामि हिरण्यभाद्रमदोः पूर्णदानमातुर्योधानीति वेदनां ब्रह्मणोपहरति एकस्यैव यजमानाय स्तेजों ददाति पुष्पाक्षदान गृहीत्वा पूलाक्षंदं जाता पట్టుకొని तब शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्न वदनं ध्याये सर्व विघ्नोप शान्तये यस्यः द्विरद वक्राद्यः पारिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमहाश्रये श्रीं हरिः गोविंद गोविंद गोविंदः आद्यश्री भगवतो महापुरुषस्य महाविष्णु वराज्ञेय प्रवर्तमानस्य आद्यब्रह्मणः द्वितीया प्रहार्दें श्रीं श्वेतवराहकल्पे वैवस्वतः मन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शालयवाहनाजके बौद्धावतारी रामक्षेत्रे कृष्णा कावेरी उर्वय मध्यप्रदेशेऽस्मिन् वर्तमाने व्यवहारिके चान्द्रहामानेन अस्याघां प्रभुवादिं षष्ठीं संवत्सराणां मध्यस्थे विश्वावसुः नाम संवत्सरे उत्तरायणी शशिर ऋतुः फाल्गुणमासे शुक्लपक्षे त्रयोदशम्यां तिथोवासरः वासरस्तुः अतः शुभ नक्षत्र शुभ योग शुभ कर्णाय वन्गुणा विशेषण विशिष्टायामस्यां शुभदिदों श्री भगवदाज्ञया भगवत कैंकर्य रूपं श्रीमन्नारायण प्रत्यर्थं श्री भूनीला समेत श्री अनंतपद्मनाभ स्वामी देवता मुख्यस्ते श्री भूनीला समेत श्री अनंतपद्मनाभ स्वामी देवता प्रत्यर्थं अतः शुभ स्वीकार महोत्सवांगभूतम् अतः विश्वक्सेन देवताराधनं करिष्येति संकल्प्य आवाहिता श्री विश्वक्सेन देवताभ्यो नमः पूर्ण कटला जोड़े विश्वक्सेन देवताभ्यो नमः पूर्वे त्रितः एवं गुणाविशेषण विशिष्टायमस्यां यजमानस्याः कौण्डिन्यगोत्रोद्भवस्य श्रीनिवासाचार्य शर्मणामस्यां धर्मकान्तायाः अनुसूयमानाम्याहमस्यां यजमानस्याः क्षेमस्थैर्याधैर्यः अभयमायुरारोग्यमैश्वर्याभिवृद्ध्यर्थं धर्मार्थकामिमोक्षाः चतुर्विधफलपुरुषार्थसिद्ध्यर्थं दिवमुखोत्पादां दुःस्वप्नां दुष्यगुणानाघामिं सूचिताः वर्तमानवर्तिष्यमाना दुष्टारिष्टदोषपीडापरिहारार्थमाध्यात्मिकामादिदेविका आदिभौतिका घनघनवजनिकतापत्रयादि उपशमनार्थम् अस्याविजमानस्याः सह कुटुम्बानामनावाञ्चाभिष्टाः फलसिद्ध्यर्थं श्री अनन्तपद्मनाभस्वामी परिपूर्णानुग्रहफलसिद्ध्यर्थं विश्वक्सेन देवताराधनं करिष्यति संकल्प्यावाहिता श्री विश्वक्सेन देवताभ्यो नमः यदा स्थानः प्रतिष्ठापयामि
शोभनार्थिकेनाय पुनरा आयोनायकः ॐ अग्निरायुष्मान् वनस्पतिभिरायुष्मान् ब्रह्मदेवत्वायुष्मानायुष्मन्तं करोमि दीर्घः आयुष्मान् भव मम ॐ शतमानं भवति शतमनन्तं भवति शतायुः पुरुषस्य आयुष्येवेन्द्रिये प्रतिष्ठते दीर्घमायुः शतमानं भवति शतायुः पुरुषस्यतेन्द्रिये आयुष्येवेन्द्रिये प्रतिष्ठते विश्वक्सेन प्रसाद सिद्धिरस्तु संकल्प्याः